द्वितीयोऽध्यायः ब्रह्मोवाच तदा कर्ण्य महादेव योगज्ञानविशारदः त्वक्तकामो न त्यजयात् सम्भोगो पार्वतीभया आजगम गृहद्वारे सूराणां निकटं शिव दैत्येन पीडितानां च शङ्करो भक्तवत्सलः देवः सर्वे परं दृष्ट्वा हरिणा च मया शिवं बभूव सुखिनाश्चेति तदा वै भक्तवत्सलम् नित्यकर्ण्यवतस्तेषां सूराणां भगवन् मम प्रत्युवाच विषण्णा दूयमानेन चेतसा प्रणम्य सुमहाप्रीत्या न्यस्कन्धाश्च निर्धरा तुष्टुभुः शङ्करं सर्वे मया च हरिणा मुने देवा ऊचुः देवदेव महादेव करुणासागर प्रभो अन्तर्यामी सर्वेषां सर्वं जानासि शङ्कर देवकार्यं कुरु विभो रक्ष देवां महेश्वर जाहि दैत्यान् कृपान् कृत्वा तारकादिन् महाप्रभो शिव उवाच हे विष्णु हे विदे देव सर्वेषां वो मनोगतिः यत्पवीतद्वयत्तेन कोऽपि नो तन्निकातारकः यज्जातं तज्जतामेव प्रसुतं शृणुमातराः शिवरेतस्तखिलं वीर्यं को ग्रहीष्यसि मेधुना स गृह्णातिदीति प्रोच्य पातयामास तद्भुवि अग्निर्भूत्वा को बोधो हि प्रेरितः सर्वनिर्जरैः अभक्षश्चाभवं वीर्यं श्रुत्वा त्वं निखिलां तदा एतस्मिन्नन्तिरे तत्रा जगाम गिरिजामुने शिव मगविलम्बे च दर्दशरूपोऽङ्गवान् नत्वा तन्कृतिमखिलं महक्रोधयुता शिवा उवाच त्रिदशान् सर्वान् हरिप्रोविस्तकास्तदा देव्युवाच रे रे सुरगणः सर्वे यूयं द्रष्टां विशेषतः सर्वार्थसंसाधका नित्यं तदर्थं वरदुःखताः स्वार्थहेतुर्महेशानमाराध्य परमप्रभो नष्टचक्रुर्महिद्वारं वन्द्यं भवमहमसुरा मां विरुद्ध सुखं नैव केषाञ्चिदपि निर्जरा तस्मात् दुःखं भयद्यो हि दुष्टानां त्रिदिवौकसाम् ब्रह्मोवाच इत्युक्त्वा विष्णु प्रमुखान् सुरान् सर्वान् शशापसा प्रजलति प्रकोपेन शैलराजसुता शिवा